गौरी दशकम् by श्री आदिशंकराचार्य। लीलालब्धस्थापितलुप्ताखिललोकां लोकातीतैर्योगिभिरन्तश्चिरमृग्यां बालादित्यश्रेणिसमानद्युतिपुञ्जां गौरीमम्बामम्बुरुहाक्षीम् अहमीडे। गौरीमम्बामम्बुरुहाक्षीम् अहमीडे। प्रत्याहारध्यानसमाधिस्थितिबाजां नित्यं चित्ते निर्वृतिकाष्ठां कलयन्तीं सत्यज्ञानानन्दमयीं तां तनुरूपां गौरीमम्बामम्बुरुहाक्षीम् अहमीडे। गौरीमम्बामम्बुरुहाक्षीम् अहमीडे। चन्द्रापीडानन्दितमन्दस्मितवक्त्रां चन्द्रापीडालङ्कृतनीलालकबाराम् इन्द्रोपेन्द्राद्यर्चितपादाम्बुजयुग्मां गौरीमम्बामम्बुरुहाक्षीम् अहमीडे। गौरीमम्बामम्बुरुहाक्षीम् अहमीडे। आदिक्षान्ताम् अक्षरमूर्त्या विलसन्तीं भूते भूते भूतकदम्बप्रसवित्रीं शब्दब्रह्मानन्दमयीं तां तटिदाभां गौरीमम्बामम्बुरुहाक्षीम् अहमीडे। गौरीमम्बामम्बुरुहाक्षीम् अहमीडे। मूलाधारात् उत्थितवीत्या विधिरन्ध्रं सौरं चान्द्रं व्याप्य विहारज्वलिताङ्गीं येयं सूक्ष्मात् सूक्ष्मतनुस्तां सुखरूपां गौरीमम्बामम्बुरुहाक्षीम् अहमीडे। गौरीमम्बामम्बुरुहाक्षीम् अहमीडे। नित्यशुद्धो निष्कल एको जगदीशः साक्षी यस्य सर्गविधौ संहरणे च विश्वत्राणक्रीडनलोला शिवपत्नीं गौरीमम्बामम्बुरुहाक्षीम् अहमीडे। गौरीमम्बामम्बुरुहाक्षीम् अहमीडे। यस्या कुक्षौ लीनमखण्डं जगदण्डं भूयो भूय प्रादुरभूदुस्थितमेव पत्या सार्धं तां रजताद्रौ विहरन्तीं गौरीमम्बामम्बुरुहाक्षीम् अहमीडे। गौरीमम्बामम्बुरुहाक्षीम् अहमीडे। यस्य मोतं प्रोतमशेषं मणिमाला सूत्रे यद्वत् क्वापि चरं चाप्यचरं च तामध्यात्मज्ञानपदाव्या गमनीयां गौरीमम्बामम्बुरुहाक्षीम् अहमीडे। गौरीमम्बामम्बुरुहाक्षीम् अहमीडे। नानाकारैः शक्तिकदम्बैर्भुवनानि व्याप्य स्वैरं क्रीडति येयं स्वयमेका कल्याणीं तां कल्पलतामानतिभाजां गौरीमम्बामम्बुरुहाक्षीम् अहमीडे। गौरीमम्बामम्बुरुहाक्षीम् अहमीडे।
आशापाशक्लेशविनाशं विददानां पादाम्बोजध्यानपराणां पुरुषाणाम् ईशामीशार्दाङ्गहरां ताम् अभिरामां गौरीमम्बामम्बुरुहाक्षीम् अहमीडे गौरीमम्बामम्बुरुहाक्षीम् अहमीडे प्रातःकाले भावविशुद्धप्रणिधानात् भक्त्या नित्यं जल्पति गौरी दशकं यः वाचां सिद्धिं सम्पदमग्र्यां शिवभक्तिं तस्यावश्यं पर्वतपुत्री विददाति तस्यावश्यं पर्वतपुत्री विददाति तस्यावश्यं पर्वतपुत्री विददाति।